श्रीभगवद्गीता अथ द्वादशोऽध्यायः भक्तियोगो अर्जुन उवाच एवं सततयुक्ताये भक्ता स्वं पर्युपासते येषाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेशो मनो एव नित्ययुक्त उपासते श्रद्धाय परयोपेतस्ते मे युक्ततमा मतः। एतक्षरमनिग्रेश अव्यक्तं सुकृतसे सर्वग्रन्थनित्यञ्च कूटस्थमृगं संनियम्ये प्रयज्ञामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः। क्लेशोऽधिकरस्तेषा अव्यक्तं सुकृतकेतसा अव्यक्ता हि गते दुःखा देहबद्धिरव्यक्तसि एतु सर्वाणि कर्माणि मयि सन्न्यस्य मद्भरः अनन्येनैव योगेन मां ध्यायन्तो उपासते तेषां समुद्धता वृत्य संसारसागरा भवानी अचिदापर्ता मय्यावेशितचेतसा मय्येव मनः आदस्व मयि बुद्धिं निवेशय निगमिष्यसि मय्येव अतः बुद्धं न संशयः। अतः चित्तं समाधातो न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छातु धनञ्जयः। अभ्यासमश्नोषि मत्कर्म परमो भव मदर्थं कर्माणि कुर्वन् सिद्धिर्वेत्सि अतः न शक्नोषि कर्तुं मद्योगमाश्रितः। सर्वारम्भफलत्यागी तथा गुरुर्यथात्मवान् श्रेयोगी ज्ञान अभ्यास ज्ञानज्ञाननिशिष्यते ज्ञानकर्मफलत्याग निरन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्मोहो निरहङ्कार समादुःखसंशुतिः सन्तुष्टः सततं योगी यदात्मा दृढनिश्चयः मय्याप्रीतमनोबुद्धयो यो मत्कर्मसमे प्रियः यस्मानो जयते लोको न जयते जयः हर्षमर्षप्रयोगेन मुञ्चो यस्य च मे प्रियः अनिकेतः सुदीर्दक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मत्कर्मसमे प्रियः यो न हर्षति न द्वेषति न शोचति न काङ्क्षति शुभाशुभः परित्यागी भक्तिमान्यः च मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः श्रीकृष्णः सुखदुःखेषु समासङ्गविवर्जितः तुल्यानि च सुधीर्मौनि सन्तुष्टः येन केनचित् अनिकेतः सुधीर्भक्तिर्मां मे प्रियो नरः एतत् सर्वाणि गन्धिरं यदोत्मं पर्युपासते श्रद्धाना मत्परमा भक्तासेतीव मे प्रियः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संहारे भक्तियोगो नाम द्वादशोऽध्यायः। अन्नपूर्णे सदापूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्यं सिद्ध्यर्थं भिक्षां देहि च पार्वती। ॐ ब्रह्मार्पणं ब्रह्मादे ब्रह्माणो ब्रह्मणाहुत ब्रह्मबलेन गन्तव्यं ब्रह्मकर्म समाधिना हरि ओं तत्सत् ब्रह्मार्पणमस्तु।